ओम नमो भगवते गजाननाय। श्री पंचदेवताय स्तोत्रम्। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुद्धभावेने साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षातत्परान् शिवविष्णुशिवा सूर्य हेरम्बवान् प्रणमाम्यहम्। दिव्यरूपानीकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधांसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुद्धभावेने साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षातत्परान् शिवविष्णुशिवा सूर्य हेरम्बवान् प्रणमाम्यहम्। दिव्यरूपानीकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधांसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुद्धभावेने साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः। विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षातत्परान् शिवविष्णुशिवा सूर्य हेरम्बवान् प्रणमाम्यहम्। दिव्यरूपानीकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधांसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं
वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुद्धभावेने साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षातत्परान् शिवविष्णुशिवासूर्य हेरम्बवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्करहेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भु विघ्नराजाभिधां सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भितां दधाना भाषान्त एवं यततोच्यताश्रमाः